एकादश स्कन्धः अथ षष्ठोऽध्यायः फ्रम् श्लोका 1 श्रीशुक उवाच अथ ब्रह्मात्मजैर्देवैः प्रजेशैरावृतोऽभ्यगात् भवश्च भूतभव्येषु ययो भूतगणैर्वृतः इंद्रो मरुद्भिर्भगवान् आदित्या वसवोऽश्विनौ ऋभवोऽङ्गिरसो रुद्रा विश्वे साध्याश्च देवताः गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यकाः ऋषयः पितरश्चैव सविद्याधर किन्नराः द्वारकामुपसञ्जग्मुः सर्वे कृष्णदिदृक्षवः वपुषा येन भगवान् नरलोकमनोरश्रमः यशोवितेने लोकेषु सर्वलोकमलापहम् तस्या विभ्राजमानायां समृद्धायामहर्दिभिः यचक्षता वितृप्ताक्षाः दृष्टम् अद्भुतदर्शनम् कृष्णम् अद्भुतदर्शनम्
स्वर्गोद्यानोपगैर्माल्यैः छादयन्तो यदुत्तमम् वीर्भिश्चित्रपतार्थाभिः तुष्टुवुर्जगदीश्वरम् देवा ऊचुः नतास्मते नाथ पदारविन्दं बुद्धीन्द्रियः प्राणमनो वचोभिः यच्चिन्त्यते अन्तर्हृदि भावयुक्तैः मुमुक्षुभिः कर्ममयोरुपाशात् त्वन्मायया त्रिगुणया आत्मनि दुर्विभाव्यम् व्यक्तं सृजस्यवसि लुम्पसि तद्गुणस्तः नैतैर्भवान् अचितकर्म विरज्यते वै விசர்க்கம் கிடையாது. நைதைர்பவான் அஜித கர்ம விரஜ்யதே வை யத்ஸ்வே சுகே அவ்யவஹிதே அபிரதோ ந வத்யஹ शुद्धृणां न तु तथेद्यदुराशयानाम् विद्याश्रुताध्ययनदान तपक्रियाभिः तत्त्वात्मना वृषभते यशसि प्रवृद्ध सत्श्रद्धया श्रवण संवृतया यथा स्यात्
ध्यानस्तवाङ्घ्रिरशुभाशय धूमकेतुः क्षेमाय यो मुनिभिरार्द्रहृदो ह्यमानः यः सात्वतैः समविभूतय आत्मवद्भिः व्यूहेर्चितस्तवनशस्वरतिक्रमाय यश्चिन्त्यते प्रयतपाणिभिरध्वराग्नौ त्रय्यानिरुक्तविधिनेश हविर्गृहीत्वा अध्यात्मयोग उत योगभिरात्ममायाम् जिज्ञासुभिः परमभागवतैः परिष्टः पर्युष्टया तव विभो वनमालयेयम् संस्पर्धिनी भगवती प्रतिपत्तिवत् श्रीः यः सुप्रणीतम् अमुयार्हणमाददन्नो भूयात् सदाङ्घ्रिरशुभाशय धूमकेतुः केतुस्त्रिवक्रम अयुतस्त्रिपतत्पताको यस्ते भयाभयकरो असुरदेव चम्भोः स्वर्गाय साधुषु कलेषु इतराय भूमन्
पादः पुनातु भगवन् भजताम् अघं नः। तस्योत्तगाव इव यस्य वशे भवन्ति। ब्रह्मादयस्तनुभृतो मिथुरर्थ्यमानाः। कालस्य ते प्रकृतिपूरुषयोः परस्य। शम्नस्तनोतु चरणः पुरुषोत्तमस्य। अस्यासि हेतुरुदयस्थिति संयमानाम्। अव्यक्तजीवमहताम् अपि कालमाहुः। सोऽयं तृणाभिरखिलापचये प्रवृत्तः। कालो गभीरय उत्तम पूरुषस्त्वम्। त्वत्तः पुमान् समधिगम्य यया स्ववीर्य। यया स्ववीर्यम् दत्ते महान्तमिव गर्भम् अमोघ वीर्यः। तोयं तयानुगत आत्मन आण्डकोशम्। हैमं ससज्ज बहिरा हैमं ससज्ज बहिरावरणैर्पेतम्।
तत्तस्तुषश्च जगतश्च भवानधीशो यन्मायया इत्थगुणविक्रिययोपनीतान् अर्थाजुषन्नपि हृषीकपतेन लिप्तो येन्ये स्वतः परिहृतादपि बिभ्रति स्म तत्तस्थुषश्च जगतश्च भवानीशो मायावलोकलवदर्शित भावहारी भ्रूमण्डल रहित सौरत मन्त्रशौण्डैः पत्न्यस्तु षोडश सहस्रमणङ्गबाणैः यस्येन्द्रियं विमथितुं करणैर्न विभ्यः विभ्यस्तवामृतकथोदवः स्त्रीलोक्याः पादावनेज सरितः शमलानि हन्तुम् आनुश्रवं श्रुतिभिरङ्घ्रिजमङ्गसङ्गैः तीर्थद्वयं शुचिषदस्त उपस्पृशन्ति बादरायणिरुवाच इत्यभिष्टूय विबुधैः शेषशतधृतर्हरिम् अभ्यभाषत गोविन्दं प्रणम्याम्बरमाश्रितः श्री हरये नमः। श्री हरये नमः। श्री हरये नमः। श्री हरये
भवानी